भज गोविन्दम्। योगरतो वा भोगरतो वा संगरतो वा संगविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव। सत्संगत्वे निरसंगत्वं निस्संगत्वे निर्मोहत्वं निर्मोहत्वे निश्चलत्वं निश्चलत्वे जीवनमुक्तिः। पुनरपि जननः पुनरपि मरणं पुनरपि जननी जठरे शयनम्। इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे। भज गोविन्दं भज गोविन्दम् गोविन्दं भज मूढमते। भज गोविन्दम्। योगरतो वा भोगरतो वा संगरतो वा संगविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव। सत्संगत्वे निरसंगत्वं निस्संगत्वे निर्मोहत्वं निर्मोहत्वे निश्चलत्वं निश्चलत्वे जीवनमुक्तिः। पुनरपि जननः पुनरपि मरणं पुनरपि जननी जठरे शयनम्। इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे। भज गोविन्दं भज गोविन्दम् गोविन्दं भज मूढमते। भज गोविन्दम्। योगरतो वा भोगरतो वा संगरतो वा संगविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव। सत्संगत्वे निरसंगत्वं निस्संगत्वे निर्मोहत्वं निर्मोहत्वे निश्चलत्वं निश्चलत्वे जीवनमुक्तिः। पुनरपि जननः पुनरपि मरणं पुनरपि जननी जठरे शयनम्। इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे। भज गोविन्दं भज गोविन्दम् गोविन्दं भज मूढमते। भज गोविन्दम्।
योगरतो वा भोगरतो वा संगरतो वा संगविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव सत्संगत्वे निरसंगत्वं निस्संगत्वे निर्मोहत्वं निर्मोहत्वे निश्चलत्वं निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा संगरतो वा संगविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव सत्संगत्वे निरसंगत्वं निस्संगत्वे निर्मोहत्वं निर्मोहत्वे निश्चलत्वं निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा संगरतो वा संगविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव सत्संगत्वे निरसंगत्वं निस्संगत्वे निर्मोहत्वं निर्मोहत्वे निश्चलत्वं निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा
संगरतो वा संगविहीनः यस्य ब्रह्मणि रमते चित्तम् नन्दति नन्दति नन्दत्येव सत्संगत्वे निरसंगत्वम् निस्संगत्वे निर्मोहत्वम् निर्मोहत्वे निश्चलत्वम् निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणम् पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा संगरतो वा संगविहीनः यस्य ब्रह्मणि रमते चित्तम् नन्दति नन्दति नन्दत्येव सत्संगत्वे निरसंगत्वम् निस्संगत्वे निर्मोहत्वम् निर्मोहत्वे निश्चलत्वम् निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणम् पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दम् गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा संगरतो वा संगविहीनः यस्य ब्रह्मणि रमते चित्तम् नन्दति नन्दति नन्दत्येव सत्संगत्वे निरसंगत्वम् निस्संगत्वे निर्मोहत्वम् निर्मोहत्वे निश्चलत्वम् निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणम् पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा संगरतो वा संगविहीनः
यस्य ब्रह्मणि रमते चित्तम् नन्दति नन्दति नन्दत्येव सत्सङ्गत्वे निरसङ्गत्वम् निस्सङ्गत्वे निर्मोहत्वम् निर्मोहत्वे निश्चलत्वम् निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणम् पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तम् नन्दति नन्दति नन्दत्येव सत्सङ्गत्वे निरसङ्गत्वम् निस्सङ्गत्वे निर्मोहत्वम् निर्मोहत्वे निश्चलत्वम् निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणम् पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तम् नन्दति नन्दति नन्दत्येव सत्सङ्गत्वे निरसङ्गत्वम् निस्सङ्गत्वे निर्मोहत्वम् निर्मोहत्वे निश्चलत्वम् निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणम् पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः
यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव सत्सङ्गत्वे निरसङ्गत्वं निस्सङ्गत्वे निर्मोहत्वं निर्मोहत्वे निश्चलत्वं निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव सत्सङ्गत्वे निरसङ्गत्वं निस्सङ्गत्वे निर्मोहत्वं निर्मोहत्वे निश्चलत्वं निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव सत्सङ्गत्वे निरसङ्गत्वं निस्सङ्गत्वे निर्मोहत्वं निर्मोहत्वे निश्चलत्वं निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः
यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव सत्सङ्गत्वे निरसङ्गत्वं निस्सङ्गत्वे निर्मोहत्वं निर्मोहत्वे निश्चलत्वं निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव सत्सङ्गत्वे निरसङ्गत्वं निस्सङ्गत्वे निर्मोहत्वं निर्मोहत्वे निश्चलत्वं निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव सत्सङ्गत्वे निरसङ्गत्वं निस्सङ्गत्वे निर्मोहत्वं निर्मोहत्वे निश्चलत्वं निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः
यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव। सत्सङ्गत्वे निरसङ्गत्वं निस्सङ्गत्वे निर्मोहत्वं निर्मोहत्वे निश्चलत्वं निश्चलत्वे जीवनमुक्तिः। पुनरपि जननः पुनरपि मरणं पुनरपि जननी जठरे शयनम्। इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे। भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। भज गोविन्दम्। योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव। सत्सङ्गत्वे निरसङ्गत्वं निस्सङ्गत्वे निर्मोहत्वं निर्मोहत्वे निश्चलत्वं निश्चलत्वे जीवनमुक्तिः। पुनरपि जननः पुनरपि मरणं पुनरपि जननी जठरे शयनम्। इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे। भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। भज गोविन्दम्। योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव। सत्सङ्गत्वे निरसङ्गत्वं निस्सङ्गत्वे निर्मोहत्वं निर्मोहत्वे निश्चलत्वं निश्चलत्वे जीवनमुक्तिः। पुनरपि जननः पुनरपि मरणं पुनरपि जननी जठरे शयनम्। इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे। भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। भज गोविन्दम्। योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं
नन्दति नन्दति नन्दत्येव सत्सङ्गत्वे निरसङ्गत्वं निस्सङ्गत्वे निर्मोहत्वं निर्मोहत्वे निश्चलत्वं निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव सत्सङ्गत्वे निरसङ्गत्वं निस्सङ्गत्वे निर्मोहत्वं निर्मोहत्वे निश्चलत्वं निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव सत्सङ्गत्वे निरसङ्गत्वं निस्सङ्गत्वे निर्मोहत्वं निर्मोहत्वे निश्चलत्वं निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव
नन्दत्येव सत्सङ्गत्वे निरसङ्गत्वम् निस्सङ्गत्वे निर्मोहत्वम् निर्मोहत्वे निश्चलत्वम् निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणम् पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव सत्सङ्गत्वे निरसङ्गत्वम् निस्सङ्गत्वे निर्मोहत्वम् निर्मोहत्वे निश्चलत्वम् निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणम् पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दम् गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव सत्सङ्गत्वे निरसङ्गत्वम् निस्सङ्गत्वे निर्मोहत्वम् निर्मोहत्वे निश्चलत्वम् निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणम् पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दम् गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव
सत्संगत्वे निरसंगत्वम् निस्संगत्वे निर्मोहत्वम् निर्मोहत्वे निश्चलत्वम् निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणम् पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा संगरतो वा संगविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव सत्संगत्वे निरसंगत्वम् निस्संगत्वे निर्मोहत्वम् निर्मोहत्वे निश्चलत्वम् निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणम् पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा संगरतो वा संगविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव सत्संगत्वे निरसंगत्वम् निस्संगत्वे निर्मोहत्वम् निर्मोहत्वे निश्चलत्वम् निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणम् पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा संगरतो वा संगविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव सत्संगत्वे निरसंगत्वम्
निस्सङ्गत्वे निर्मोहत्वम् निर्मोहत्वे निश्चलत्वम् निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणम् पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव सत्सङ्गत्वे निरसङ्गत्वम् निस्सङ्गत्वे निर्मोहत्वम् निर्मोहत्वे निश्चलत्वम् निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणम् पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव सत्सङ्गत्वे निरसङ्गत्वम् निस्सङ्गत्वे निर्मोहत्वम् निर्मोहत्वे निश्चलत्वम् निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणम् पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव सत्सङ्गत्वे निरसङ्गत्वम् निस्सङ्गत्वे निर्मोहत्वम्
निर्मोहत्वे निश्चलत्वम् निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणम् पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा संगरतो वा संगविहीनः यस्य ब्रह्मणि रमते चित्तम् नन्दति नन्दति नन्दत्येव सत्संगत्वे निरसंगत्वम् निस्संगत्वे निर्मोहत्वम् निर्मोहत्वे निश्चलत्वम् निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणम् पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा संगरतो वा संगविहीनः यस्य ब्रह्मणि रमते चित्तम् नन्दति नन्दति नन्दत्येव सत्संगत्वे निरसंगत्वम् निस्संगत्वे निर्मोहत्वम् निर्मोहत्वे निश्चलत्वम् निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणम् पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दम् योगरतो वा भोगरतो वा संगरतो वा संगविहीनः यस्य ब्रह्मणि रमते चित्तम् नन्दति नन्दति नन्दत्येव सत्संगत्वे निरसंगत्वम् निस्संगत्वे निर्मोहत्वम् निर्मोहत्वे निश्चलत्वम्
निश्चलत्वे जीवनमुक्तिः पुनरपि जननः पुनरपि मरणम् पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दम् गोविन्दं भज मूढमते।